शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजौ प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। यस्य स्मृतवक्रात्याः पारिषद्या परषदौ विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रीकान्तो माधुरो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननौ। भगवन्नाम साम्राज्य लक्ष्मी सर्वस्य विग्रहो श्रीमद् बोधेन्द्र योगीन्द्र देशिकेन्द्रम् उपास्महे। ईशे तस्य च नामनि प्रविमलं ज्ञानं दयोरूर्जितो प्रेम प्रेम च तत्परेषु विरति च अन्यत्र सर्वत्र च। ईशेषा करुणा च यस्य नियधा वृद्धिः हृदयस्याभियो तं वन्दे नररूपमन्दकरिपुं श्रीवेङ्कटेशं गुरुं। भगवन्नाम बोधेन्द्र श्रीधरारात्मविग्रहो श्रीमद्वेङ्कटरामाज्ञ देशिकेन्द्रम् उपास्महे। नाम साम्राज्यरूपाणां बोधेन्द्र श्रीधरात्मनां प्रणामं ये प्रकुर्वन्ति देशामपि नमो नमः। प्रह्लाद नारद पराशर पुण्डरीक व्यास अम्बरीश सुखसौनक विश्वदाल्व्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परम भागवतान् स्मरामि। ये तन्निर्विद्यमानानाम् इच्छताम् अकृतो वयं योगीनां निर्णीतौ हरे नामानुकीर्तनं हरेर्नामेव नामेव नामेव मम जीवनं कलौ नास्त्येव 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 गतिरन्यथा विसृज्य लज्जां योदीते मन्नामानि निरन्तरं कुलकोटिसमायुक्तो लभते मामकं पदं। विष्णोर्गानं च नृत्यं च नटनं च विशेषतः ब्रह्मण् ब्राह्मणजातीनां कर्तव्यं नित्यकर्मवत् कालक्षेपो न कर्तव्यः क्षीणमायु क्षणे क्षणे यमस्य करुणा नास्ति कर्तव्यं हरिकीर्तनं न अहं वसामि वैकुण्ठे न योगी हृदये रवो मद्भक्ता यत्र गायन्ति तत्र तिष्ठामि नारद। कले दोषनिधे राजन् अस्दिह्येहो महान् गुणः कीर्तनादेव कृष्णस्य मुग्बन्ध परं व्रजेत् कलौ कल्मषसिद्धानां पापद्रव्योपजीविनां विधिक्रियाविहीनानां गतिः गोविन्दकीर्तनौ। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टबहुर्धराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। वैदेही सहितं सुरद्रुमदले हैमे महामण्डपे मध्ये पुष्पगमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति परवञ्जनसुदे तत्त्वं मुनिभ्यः परं व्याख्यातं भरताभिः परिवृतं रामं भजे श्यामलम्। कस्तूरी तिलकं ललाटपलके वक्षस्थले कौस्तुभं नासाग्रे नवमौस्तिकं करदले वेणुं हरे कङ्गणं सर्वाङ्गे हरिचन्दनं च कलयन्
खण्डे च मुक्तावलिं गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः परित्राणाय साधूनां विनाशाय स दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे समचरण सरोजं सान्त्रनीलाम्बुदावुं जगन निगितपाणिं वन्दनं वन्दनानां तरुण तुलसी बाला कंदरं कंजनेत्रं सदय तवलहासं विठ्ठलं चिन्तयामि अंजनानंदनं वीरं जानकी शोकनाशनं कविसमक्षहन्तारं वन्दे लङ्काभयङ्करं बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाट्यं वाक्पटुत्वं च हनुमद् स्मरणात् भवेत् जय जय आलोट्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायण सदा नारायण सदा आ